हरिः ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः 27तमं दिनम्। तत्र गतकक्ष्यायां वयं तत्र आत्मज्ञानप्रकरणं वयं समापितवन्तः। तत्र द्वादशश्लोकतः 25तमश्लोकपर्यन्तं तत्र आत्मज्ञान लक्षणानि प्रोक्तानि, तानि वयं दृष्टवन्तः। ततः परम् अग्रे वयं त्रीन् श्लोकान् वयम् अद्य पश्यामः। अत्र एकं ज्ञातव्यम्, आदौ अत्र क्रमः एतादृशः अत्र दृश्यते, यत्र आदौ उपदेशस्य आरम्भे कृष्णः वदति असोच्येषु शोकः न करणीयः इति। किमर्थं न करणीयः, किमर्थं एते अशोच्याः सन्ति इति पृच्छामश्चेत् तत्र त्रिधा तत्र उत्तरं दीयते। एकं, ते सर्वे आत्मदृष्ट्या परमार्थदृष्ट्या च ते सर्वे नित्याः, अतः शोकः न करणीयः इति तत्र प्रथमम् उक्तम्। अतः कथं ते नित्याः इति पृच्छामश्चेत् यतः आत्मा नित्यः, आत्मा अविकार्यः, एवम् आत्मनः लक्षणानि तत्र उक्तानि। उक्त्वा अतः परमार्थदृष्ट्या आत्मदृष्ट्या च ते सर्वे नित्याः सन्ति, अतः शोकः न करणीयः इति प्रथमम्। द्वितीयं तु अस्तु, आत्मदृष्ट्या शोकः न करणीयः, परन्तु अनात्मा तु नश्यति खलु, अनात्मदृष्ट्या तत्र शोकः भवति इति पृच्छामः चेत् तत्रैव उत्तरम् अग्रिमत्रिषु श्लोकेषु वर्तते। तत्र अग्रिमत्रिषु श्लोकेषु अनात्मदृष्ट्या अपि शोकः न करणीयः। किमर्थं न करणीयः इति तत्र कारणम् अग्रे उच्यते। ततः परं तृतीयं किं भवति, अस्तु अनात्मदृष्ट्या अपि शोकः न करणीयः, तर्हि अत्र अधर्मः खलु, अन्यस्य कस्यचित् मरणं तु अधर्माय कल्पते खलु, अतः अधर्मः तत्र विद्यते, अतः अधर्मं करोमि इति मम शोकः वर्तते इति चेत् तथापि शोकः न करणीयः इति तत्र पुनः धर्माधर्मविचारं करोति भगवान् वासुदेवः। एवं तत्र त्रिधा तत्र किमर्थं शोकः न करणीयः इति त्रिधा तत्र उत्तरम् उच्यते। तत्र प्रथमं तु आत्मविवरणम् अथवा आत्मप्रकरणं तत् समाप्तम्। इदानीं वयम् अनात्मदृष्ट्या कथं शोकः न करणीयः तद् अग्रे वयं पश्यामः। ततः पूर्वं गतकक्षायाम् अस्माभिः दृष्टं कुत्र अव्यक्तोऽयमचिन्त्योऽयम् इति अस्माभिः दृष्टं। तत्र किञ्चित् विवरणं दातुम् इच्छामि। अत्र वस्तुतः अत्र सारः अयमेव विद्यते। अत्र कथम् आत्मनः स्वरूपं ज्ञास्यामः इति चेत् आत्मा अव्यक्तः, आत्मा अचिन्त्यः इति अस्माभिः स्पष्टम् अवगन्तव्यं भवति। अत्र अचिन्त्यः इति किम्, अव्यक्तशब्दस्य कः अर्थः, यद् इन्द्रियैः स्पर्ष्टुं न शक्यते तद् अव्यक्तम् इति उच्यते। अतः इन्द्रिय अगोचरत्वात् तद् अचिन्त्यमपि भवति। इन्द्रियैः द्रष्टुं न शक्यते, तर्हि तस्य चिन्तनम् अपि न शक्यते, अतः तद् अचिन्त्यम् इत्यपि अस्माभिः दृष्टम्। अत्र अव्यक्तम् इत्यत्र किञ्चित् विचारणीयं भवति। अत्र अव्यक्तं नाम किं न इत्युक्ते अस्माभिः पूर्वं दृष्टम् इन्द्रियैः अदृष्टम् अव्यक्तम् इति अस्माभिः अवगतम्। अत्र शास्त्रे तस्य विवरणम् एतादृशं दीयते। अव्यक्तशब्दस्य विवरणम् एतादृशं वर्तते, अथवा लक्षणम् एतादृशं वर्तते। सर्वप्रमाण अगोचरम् अव्यक्तम् इति उच्यते, अवगम्यते इति मन्ये। इत्युक्ते केनापि प्रमाणेन तस्य स्पर्शः न शक्यते इति तदेव अव्यक्तम् इति तत्र अर्थः कल्प्यते, न कल्प्यते, सः एव अर्थः उच्यते तत्र।
अत्र प्रमाणं नाम किम्? अत्र प्रमाणं नाम येन ज्ञानजननं भवति तत् प्रमाणम् इत्युक्ते येन साधनेन ज्ञानकरणं भवति तत् प्रमाणम् इति उच्यते. सो मीडियम् आफ् नालेज् तत् प्रमाणम् इति उच्यते. अत्र इन्द्रियमपि प्रमाणं भवति, यतः इन्द्रियैः साक्षात् ज्ञानजननं ज्ञानकरणं तत्र भवति इति कारणेन इन्द्रियाणि अपि प्रमाणानि भवन्ति. आदौ अस्माभिः किं दृष्टम्? इन्द्रियैः न स्पृश्यते तद् अव्यक्तमिति. वस्तुतः शास्त्रे किम् उच्यते? प्रमाणैः यद् न दृश्यते, यद् न स्पृश्यते तद् अव्यक्तम् इति उच्यते. अतः प्रमाणं नाम न केवलम् इन्द्रियाणि, अन्यानि ज्ञानजनकानि अपि तत्र प्रमाणानि भवितुम् अर्हन्ति. अतः प्रायशः तत्र प्रमाणविधं वयं पश्यामः चेत् तत्र प्रत्यक्ष अनुमान इत्यादि प्रमाणानि भवन्ति. अतः केनचित् प्रमाणेन अपि अस्य वर्णनं वा अस्य स्पर्शः वा न शक्यते इति तत्र भावः. अतः अत्र पूर्वम् अस्माभिः दृष्टं क्वचित् अत्र probably 216 and 217 in the Bhashyam we have seen. शास्त्रं तु अन्त्यं प्रमाणं चेत् तर्हि शास्त्रेण कथम् आत्मबोधः क्रियते इति तत्र प्रश्नः कल्प्यते. तस्य उत्तरं तु अग्रे उच्यते. आत्मा स्वयं प्रकाशितः भवति. आत्मनः आवरणं यदस्ति तस्यैव नाशः शास्त्रेण क्रियते, परन्तु आत्मा तु स्वयं प्रकाशितः भवति इत्येतत् अस्माभिः पूर्वं दृष्टम्. अतः अत्र किं ज्ञातव्यं? शास्त्रमपि प्रमाणं भवति, तेन शास्त्रेण अपि अस्य विवरणं कर्तुं न शक्यते इत्येव तत्र भावः प्रथमम्. अत्र द्वितीयं किम् इत्युक्ते प्रमाणम् इत्यस्य प्रथमम् अव्यक्तम् इत्यस्य लक्षणं वयं दृष्टवन्तः. सर्वप्रमाण अगोचरम् अव्यक्तमिति. इदानीं प्रमाणं नाम किम् इति पृच्छामः चेत् what do we say as a pramana? So this may be little boring sometimes, but we'll spend 5 minutes on this. अत्र किं नाम प्रमाणम् इति चेत् यद् ज्ञानं जनयति तत् प्रमाणं, परन्तु प्रमाणस्य अपि किञ्चित् लक्षणम् अस्ति. किं लक्षणम् इति पृच्छामः चेत् तदेव प्रमाणं भवति यत् तादृशं ज्ञानं जनयति. तन्नाम यत् अनधिगत अबाधित असन्दिग्ध अर्थवत् ज्ञानं जनयति तदेव प्रमाणम् इति उच्यते. So the pramanam means one which generates the knowledge of that sort. So कीदृशं ज्ञानम्? अनधिगतम् असन्दिग्धम् अबाधितम् अर्थवत् ज्ञानं यत् जनयति तत् प्रमाणं. वस्तुतः प्रमाणस्य बहूनि लक्षणानि सन्ति, परन्तु एतद् एकं, तेषु एतद् एकं भवति. अस्तु, अत्र प्रथमम् अनधिगतं ज्ञानं नाम यद् अत्र प्रमाणानि बहूनि सन्ति इत्यत्र मया अत्र उदाहरणार्थं प्रत्यक्षप्रमाणं स्वीक्रियते. इन्द्रियाणि वयं स्वीकुर्मः, तदाधारीकृत्य वयम् अवगच्छामः. अत्र अनधिगतं ज्ञानं यत् जनयति, असन्दिग्धं ज्ञानं यत् जनयति, अबाधितं ज्ञानं यत् जनयति, अर्थवत् ज्ञानं यत् जनयति तदेव प्रमाणम् इति अङ्गीक्रियते. अतः अनधिगतं नाम किम्? यत् ज्ञानम् अन्येन केनापि प्रमाणेन जनयितुं न शक्यते तत् अनधिगतम् इति उच्यते. तन्नाम अहं यदि अत्र रूपविषये चक्षुः प्रमाणम् इति, अत्र चक्षुरिन्द्रियं प्रमाणम् इति उच्यते. अतः रूपं नाम the shape or color. So तद् रूपविषये चक्षुरिन्द्रियं प्रमाणम् उच्यते, परन्तु तद् रूपं तु अन्येन केनचित् प्रमाणेन, श्रोत्रेन्द्रियेण वा अन्येन इन्द्रियेण वा तस्य ग्रहणं न शक्यते. केवलं चक्षुरिन्द्रियेण एव तस्य ग्रहणं शक्यते. अतः तादृशं ज्ञानं चक्षुरिन्द्रियं जनयति. अतः चक्षुरिन्द्रियं प्रमाणं भवति. रूपविषये चक्षुरिन्द्रियं प्रमाणं, यतः तादृशं ज्ञानम् अन्येन केनचित् प्रमाणेन इन्द्रियेण वा न जन्यते इति कारणेन तत् रूपविषये प्रमाणं भवति.
तद् अनधिगतं ज्ञानम् इति उच्यते। अनन्तरम् अबाधितं नाम यत् ज्ञानम् अन्येन केनचित् प्रमाणेन बाधितं न भवति तद् अबाधितम् इति उच्यते। एकम् उदाहरणम् इति पश्यामः चेत् अत्र साक्षात् वयं चक्षुषा यदि चक्षुर्भ्यां यदि पश्यामः, अत्र भूमिं वयं पश्यामः चेत् तत्र समतलम् इति दृश्यते। तद् ज्ञानं वस्तुतः समीचीनं वर्तते वा इति पृच्छामः चेत् अत्र वस्तुतः प्रत्यक्षज्ञानं तु साक्षात् भूमिः समतला वर्तते इति ज्ञायते। परन्तु भूगोलशास्त्रेण किम् उच्यते? भूमिः गोलरूपा वर्तते इत्येव तत्र उच्यते। अतः प्रथमं प्रत्यक्षज्ञानं किम् अस्ति? भूमिः समतला वर्तते इति प्रत्यक्षज्ञानं। तस्य ज्ञानस्य बाधः अथवा बाधनं केन क्रियते? शास्त्रेण क्रियते। अतः तद् ज्ञानम् अधुना बाधितं भवति। अतः भूमिः समतला वर्तते इत्यत्र चक्षुः अथवा चक्षुरिन्द्रियं प्रमाणं नास्ति। किमर्थं? तेन जनितं ज्ञानं तु बाधितं वर्तते। अतः अबाधितं ज्ञानं यत् जनयति तदेव प्रमाणम्। अतः भूमिः गोलरूपा अथवा भूमिः समतला इत्यत्र तु चक्षुरिन्द्रियं प्रमाणं नास्ति। अतः अबाधितं ज्ञानं जनयेत् इति तत्र द्वितीयं। तृतीयम् असन्दिग्धम्। अत्र यद् ज्ञानं तेन जन्यते तत्र सन्देहः मा भूत् इति तत्र आशयः। तन्नाम चक्षुरिन्द्रियेण यत्किमपि दृश्यते तद् प्रायशः दर्शनावसरे तद् उदाहरणार्थं रामः कश्चन गच्छति चिन्तयामः। चक्षुरिन्द्रियेण तद् रूपं दृष्ट्वा ओ अयं रामः इति वयं भावयामः। परन्तु रामः वा इति यदि सन्देहः भवति तदानीम् अन्यस्य प्रमाणस्य तत्र सहायता भवति। वयं साक्षात् पृच्छामः अथवा अन्यं कमपि वयं पृच्छामः अथवा साक्षात् तमेव पृच्छामः भवान् रामः वा इति। अतः यदि सन्देहरहितं ज्ञानं भवति तदानीं तस्य ज्ञानस्य तत् प्रमाणं भवति। अतः तद् असन्दिग्धम् इति वयं वदामः। असन्दिग्धं ज्ञानं यत् जनयति तत् प्रमाणम् इति ज्ञातव्यम्। अग्रे अर्थवत् भवेत् तत् ज्ञानम् इत्युक्ते सम् मीनिङ्ग्फुल् नालेज् इट् शुड् जनरेट्। सो एवम् अनधिगतम् अबाधितम् असन्दिग्धम् अर्थवत् ज्ञानं यत् जनयति तदेव प्रमाणम् इति उच्यते। अतः बहुषु लक्षणेषु प्रमाणस्य एकं लक्षणमिदम् अनधिगत अबाधित असन्दिग्ध अर्थवत् ज्ञानकरणं प्रमाणम् इति उच्यते। So why we are telling this? अत्र सर्वप्रमाणागोचरम् अव्यक्तम् इत्यनेन बहूनि प्रमाणानि सन्ति। अत्र प्रत्यक्ष अनुमान इत्यादीनि बहूनि प्रमाणानि सन्ति। तेषु केनापि प्रमाणेन अयमात्मा न दृश्यते न स्पृश्यते इत्येव तत्र भावः प्रथमम्। अस्तु, तर्हि न दृश्यते। अस्तु, तर्हि अत्र यदि तद् अव्यक्तम् इन्द्रियागोचरम् अस्ति इति वयं वदामः तर्हि तस्य अवगमनं वयं कथं प्राप्तुं शक्नुमः इति पृच्छामः चेत् तत्र एकं लौकिक उदाहरणं द्रष्टुं शक्नुमः। इदानीं कश्चन अन्धः कश्चन अस्ति इति चिन्तयामः। अन्धः कः? तस्य तेन किमपि द्रष्टुं न शक्यते इत्येव सः अन्धः खलु। सः अन्धः कश्चन अस्ति इति चिन्तयामः। तेन किमपि रूपम् आजन्म न दृष्टम् इति चिन्तयामः। यदा जन्म प्राप्तं तदानीमेव सः अन्तः अस्ति, बार्न् ब्लैण्ड्। अतः तस्य रूपविषये तस्य ज्ञानं किमपि नास्ति। अतः तादृशं प्रति वयं कथं वर्णस्य व्यवहारं कर्तुं शक्नुमः? अयं नीलवर्णः, अयं कृष्णवर्णः, अयं रक्तवर्णः, एतादृशव्यवहारः तेन सह कथं शक्यते? उदाहरणार्थं कश्चन अस्ति, वयं कश्चन अस्ति इति चिन्तयामः। मम प्रकोष्ठे कश्चन अन्धः कश्चन अस्ति। अहं बहिः गच्छामि, तम् अन्धम् अहं वदामि, ए भोः, गणेशः इति कश्चन मम मित्रम् आगच्छति,
तस्मै इदं पुस्तकं ददाति इति पुस्तकम् अहम् उत्पीठिकायाः उपरि स्थापयित्वा अहं वदामि, अहं नीलपुस्तकम् उत्पीठिकायाः उपरि अहं स्थापितवान्, गणेशाय ददातु इति अहम् उक्त्वा गच्छामि। इदानीं गणेशः आगच्छति, सः पृच्छति, भोः अत्र अशोकः किमपि पुस्तकं दत्तवान् वा इति। आम् दत्तवान्, अत्र उत्पीठिकायाम् अस्ति, स्वीकरोतु इति सः वदति। उत्पीठिकायां बहूनि पुस्तकानि सन्ति। ततः पुनः गणेशः पृच्छेत्, अत्र बहूनि पुस्तकानि सन्ति, तेषु किं पुस्तकं सः दत्तवान् इति पृच्छ्यते चेत् गणेशेन, तदानीं सः अन्तः वदति, नीलपुस्तकम् अस्ति वा? आम् अस्ति। नीलपुस्तकं स्वीकृत्य गच्छतु इति वदति। सो वस्तुतः अयं व्यवहारः मया दृष्टः। सो दिस् इस् एक्चुअल वन I have seen. सो इदानीं कथम् अन्धः नीलपुस्तकम् इति अवगच्छति, नीलपुस्तकं गृहीत्वा गच्छति इति सः वदति। सो कथं सः पुस्तकम् अवगच्छति, तद् स्पृष्ट्वा अत्र एतत् पुस्तकम् इति अवगच्छति। परन्तु यदि अहं नीलपुस्तकम् अत्र उत्पीठिकायां स्थापयामि, तद् गणेशाय ददाति इति वदामः चेत्, नीलपुस्तकं गृहीत्वा, नीलपुस्तकम् अस्ति वा? आम् अस्ति। तर्हि नीलपुस्तकं स्वीकरोतु इति सः वदति। कथं सः नीलपुस्तकम् इति वदति? इत्युक्ते तत्र किम् उच्यते, वस्तुतः अन्धः नीलवर्णं न जानाति। अत्र नीलः इति वर्णः कथं भवति, तस्य अनुभवः तेन कदापि न प्राप्तः। तथापि नील इति शब्दस्य प्रयोगः तेन क्रियते। तर्हि नीलशब्दस्य कः अर्थः तस्य कृते इति पृच्छामः चेत्, तत्र वस्तुतः यथा रामायणपुस्तकं, यथा महाभारतपुस्तकं, तथा नीलपुस्तकमपि संज्ञात्वेनैव तस्य अर्थः गम्यते तेन। So he just understands like any other Ramayana pustakam or Mahabharata pustakam. That same way, Neela pustakam is another kind of book. So tatheva tena avagamyate. Idanim tam prati vayam katham vayam vadamaha Neelavarnaha kaha iti vayam katham tam bodhayamaha iti chintayamaha. So how do we teach what is blue color to him? How do we make him understand what is blue? So tarhi vayam vadamaha pashyatu idam pushpam asti, idam pushpam raktavarnam, अथवा idam pushpam नील, अस्य पुष्पस्य वर्णः नीलवर्णः इति वदामः चेत् स्पृष्ट्वा वदेत्, ओ तर्हि मृदुः अस्ति, अयं नीलवर्णः वत्। मृदुः नास्ति, यद् मृदुः अस्ति तत्सर्वं नीलवर्णः इति नास्ति इति वयं वदामः। अतः किम् उच्यते अस्माभिः, यद् स्पृश्यते तद् नीलवर्णः नास्ति, यद् जिघ्रीयते तद् नीलवर्णः नास्ति, यद् आस्वाद्यते तद् नीलवर्णः नास्ति इति वयं वदामः। सो यद्यत् तेन गृह्यते तत्सर्वं नीलवर्णः नास्ति इति वयं वदामः खलु। उदाहरणं, नीलवर्णस्य लक्षणं तस्य कृते कथं भवति? अश्रव्यः नीलवर्णः, अग्रेयः नीलवर्णः, अस्पृश्यः नीलवर्णः, अनास्वाद्यः नीलवर्णः इत्येव तत्र नीलवर्णस्य वर्णनं भवति। किमर्थम् इति चेत्, तेन केनचित् प्रमाणेन नीलवर्णस्य ग्रहणं कर्तुं न शक्यते। अतः नीलवर्णः तस्य अन्धस्य कृते अव्यक्तः वर्तते। अवगम्यते मन्ये? इदानीम् अव्यक्तौ नाम नीलवर्णः अन्धस्य कृते अव्यक्तः वर्तते। So for a blind person, the color blue is avyaktam, because with any of the pramanas, he cannot describe what is blue color. Even you can have books published on Neelavarna. Even after reading so many books, he cannot understand what is Neelavarna. He can understand this is all these are not Neelavarna, but he cannot understand what is real Neelavarna is. So सा एव स्थितिः अत्रापि आत्मनः अपि। अत्र आत्मनः ग्रहणम् अस्माकं केनापि प्रमाणेन गृहीतुम् आत्मनः ग्रहणं कर्तुं न शक्यते। अतः आत्मा अव्यक्तः वर्तते। यथा नीलवर्णः अन्धस्य कृते अव्यक्तः वर्तते, तथा आत्मा अस्माकं कृते अव्यक्तः वर्तते। तत् प्रथमम्। इदानीं द्वितीयं किं भवति? यदि चिकित्सया अथवा केनचित् मार्गेण
अन्धस्य दृष्टिः भवति इति चिन्तयामः। इदानीं तस्य दृष्टिः भवति। सः इदानीं ततः पूर्वं सः नीलवर्णस्य विवरणं सर्वमपि श्रुतवान्। इदानीं साक्षात् झटिति तस्य दृष्टिः भवति। दृष्टिं प्राप्य सः नीलवर्णं पश्यति। ओ, अयमेव नीलवर्णः वा इति सः नीलवर्णस्य अनुभवं प्राप्नोति। इदानीं किं भवति, यद्यत् तेन पूर्वं पठितम् अधीतं नीलवर्णस्य विषये तत्सर्वम् इदानीम् अनावश्यकं भवति वस्तुतः. So whatever he has read so many pages about Neelavarna, it becomes at the moment he sees the real Neelavarna, all the things that he read about Neela doesn't really, though they are all correct, he doesn't need it anymore. Okay, so तथैव अत्र नीलवर्णस्य यत् सः अधीतवान् तद् शास्त्रमेव तद् वस्तुतः। अत्र तु आत्मनः विषये यद् वयं पठामः, आत्मविवरणं तु शास्त्रेण बोध्यते। यदि साक्षात् वयं किञ्चित् अग्रे गच्छामः, प्रायशः शास्त्रस्य अपि प्रयोजनता अथवा ततः परं शास्त्रं न भवति इति तत्र सिद्धान्तः. So this may be little trickier. So even we have to leave shastram at some point in future. So that is what's said, but we will not get into that actually, because it might even confuse a lot. So it's similar to how a Neela Shastram becomes it's not anymore useful for Antha when you get Drishti. The same way, when we mature in the path of spirituality, even Shastram gets, it becomes, it doesn't have much use for him. He has to leave that Shastram at some point. So this is some outside the topic. We'll keep that little away. So we'll learn the same topic. We'll touch again in the chapters. In the second Shatkam, we will be touching upon these topics actually. So this is just a Purvapitika for this. So Ataha Kim Uchyate Yatha Neelavarnaha Andasya Krite Avyaktaha Asti Tatheva Atma Api Asmakam Krite Avyaktaha Asti Iti Asmabhi Jnatavyam. So अत्र उदाहरणत्वेन तत्र अन्धः इति स्वीकृतः, परन्तु यत्किमपि भवितुम् अर्हति. Even बधिरः अपि भवितुम् अर्हति. A deaf person cannot hear a sound, so you cannot explain what is a, I, u, all these sounds. What are those sounds? You cannot explain to the deaf person, because अयं शब्दः तस्य कृते अव्यक्तः. So तथैव अर्थः अवगन्तव्यः. अस्तु. Yeah, that is all for today. Thank you all for watching this video online. If you have any questions or feedback, you can post them in the comment section below. If you like this video, please like and share this video with others. धन्यवादः. वयं पुनः मिलिष्यामः.